न दण्डयति भगवान्। कश्चन गुरुः कदाचित् बोधनावसरे अवदत्, स्वर्गनरकलोकौ न स्तः। अस्माभिः कृतस्य उत्तमकार्यस्य फलम् एव स्वर्गः, दुष्टकार्यस्य फलं भवति नरकः इति। तदा कश्चन भक्तः उत्थाय अपृच्छत्, आर्य, पापिजनान् भगवान् नरके पातयति इत्येतत् किम् असत्यम् इति। स्वर्गनरकादिकम् अस्माकं कल्पनामात्रं, तत् उभयम् अपि अस्माकं जीवने एव अस्ति। भगवान् तु कमपि नरके न पातयति इति अवदत् गुरुः। कथं सम्भवेत् एतत्? भगवान् पापिनः नरके पातयेदेव, वादस्वरेण अवदत् सः भक्तः। क्षणं विचिन्त्य गुरुः अपृच्छत्, येषु दिनेषु पुत्रविषये महती चिन्ता अस्ति भवतः इति श्रूयते, किं तत् सत्यम् इति। भक्तः आश्चर्येण चिन्तया च गुरोः मुखम् अपश्यत्। गुरुः पुनरपि अवदत्, भवत्पुत्रः मद्यपानं कुर्वन् मद्यस्य दासः अभवत् इति मया श्रुतम्। 2-3 दिनेभ्यः पूर्वं कोलाहलं कृत्वा सः कारागृहम् अपि गतवान् इति श्रूयते। एतेन भवतः मनः दूयमानं स्यात् खलु इति। भक्तस्य मुखं म्लानं जातम्। सः दुःखेन अवदत्, सर्वं मम दौर्भाग्यस्य फलं। मम पत्नी प्रतिदिनम् अपि रोदिति, किमहं करवाणि इति। एतस्य परिहाराय अहं कञ्चित् उपायं सूचयामि किम् इति गुरुः अपृच्छत्। कृपया मार्गदर्शनं क्रियताम् इति त्वरया अवदत् शिष्यः। कदाचित् भवान् स्वपुत्रं ग्रामात् बहिः अरण्यप्रदेशं प्रति नयतु। तत्र पुत्रस्य पादौ बद्ध्वा नेत्रयोरपि बन्धनं विधाय शुष्ककाष्ठानि सङ्गृह्य अग्निं ज्वालयित्वा पुत्रम् उन्नीय अग्नौ स्थापयतु। गृहं प्रति आगत्य निश्चिन्ततया निद्रां करोतु। ततः भवतः समस्या परिहृता भवेत् इति। शिष्यः दिग्भ्रान्तः सन्, अहो, कीदृशं तुच्छं मार्गदर्शनम् एतत् इति सखेदम् अवदत्। तदा गुरुः अवदत्, भवतः पुत्रः महान्तं दोषं कृतवान्, तथापि तं दण्डयितुं भवान् न सिद्धः। एवमेव अस्माकं जनकः भगवान् अपि प्रेममयः करुणामयः च, सः अस्मान् कदापि नरके न पातयेत् इति।